हृदय छू दी उनकर। ओम आम बीजाय नमः, पैखाना के जने रास्ता होला उन्हें छू दी। ओम ह्रीं शक्तये नमः, पाद्यः पैर छू दी। ओम क्रौं कीलकाय नमः, सर्वांगेषु ऊपर से नीचे तक उनकर अंग छू दी जी। फूल जो छोड़ दें, फिर फूल ले लें और ऊपर से नीचे तक छुअत रहो। ओम ओम आं ह्रीं क्रौं यं रं लं वं सं खं सं हं सः सोऽहं शिवस्य प्राणा इह प्राणाः। ओम आं ह्रीं क्रौं यं रं लं वं सं खं सं हं सः सोऽहं शिवस्य जीव इह स्थितः। ओम आं ह्रीं क्रौं यं रं लं वं सं खं सं हं सः सोऽहं शिवस्य सर्वे इन्द्रियाणि वाङ् मनस्तक्षुः श्रोत्र घ्राण जिह्वा पाणि पाद पायुपस्थानि इहागत्य सुखं चिरं तिष्ठन्तु स्वाहा। ओम भुः पुरुषः साम सदा शिवमावाहयामि। ओम भुवः पुरुषः साम सदा शिवमावाहयामि। ओम स्वः पुरुषः साम सदा शिवाय मावाहयामि। ओम स्वामी सर्व जगन्नाथं यावत् पूजां समानकं तावत् प्रीतिभावेन लिंगेऽस्मिन् सन्निधिं कुरु। छोड़ दे और स्पर्श करें हाथ से। ओम मनोर्ज्योतिर्जुगतामाजस्य जगगं समिमं दधाति विश्वे देवासि हमादयन्तामो प्रतिष्ठा प्रतिष्ठा प्रतिष्ठास्यै प्राणा प्रतिष्ठन्तु हस्यै प्राणा प्रतिष्ठन्तु अस्यै प्राणा क्षरन्तु अस्यै देवत्तमाचार्यै मामेति सकासना। हाथ में छत ले ली, फूल ले ली नंदीश्वर भगवान के। ओम भगवान मंगलायतंगरे तदेव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तङ्घ्रिजुगं स्मरामि। लाभस्ते शान्त्यस्ते शान्तस्ते शान्तराजः एषाणमिन्द्रिबलश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजय भूतिर्दुर्वाणी।